श्रीगणेशाय नमः श्रीसद्गुरवे नमः कराभ्याम् चापम् दधानम् रेणुकात्मजम् जामदग्न्यम् भजे रामम् भार्गवम् क्षत्रियान्तकम् नमामि भार्गवम् रामम् रेणुकाचित्तनन्दनम् मोचिताम् भारतिमुत्पातो नाशनम् क्षत्रनाशनम् भयार्तस्वजनत्राणा तत्परम् धर्म तत्परम् गतवर्गप्रियं शूरम् जमदग्निसुतम् मतम् वशीकृतमहादेवम् तृप्तभूपकुलान्तकम् तेजस्विनम् कार्तवीर्य नाशनम् भवनाशनम् दक्षिणे हस्ते वामे च दधतम् धनुः रम्यम् नृगुकुलोत्तंसम् घनश्यामम् मनोहरम् शुशुद्धम् बुबद्धम् महाप्रज्ञा मण्डितम् रणपण्डितम् रामम् श्रीदत्तकरुणा भाजनम् विप्ररञ्जनम् मार्गेणाशोषिताभ्यांशम् पावनम् चिरजीवनम् य एतानि जपेत् राम नामानि सकृती भवेत् इति श्रीमत् श्री श्रीमद्वासुदेवानन्दसरस्वतीविरचितं श्री श्रीपरशुरामस्तोत्रमम् सम्पूर्णम्